विश्वविद्यालयेषु एकः उत्तमपरिसरः गुरुवायूर्परिसरः। परम्परा आधुनिकता च संयुज्य उत्तममानवानां निर्मितिः अत्र जायते। न केवलं विश्वविद्यालयः अपि च कुटुम्बमेव अत्र द्रष्टुं शक्नुमः। सुन्दरे अस्मिन् विश्वविद्यालये 400 पठन्तः सन्ति। सुशान्तवातावरणेन दुर्लभग्रन्थैः वेदैः अन्तर्जालसङ्ग्रहैश्च पूर्णः वर्तते अस्माकं ग्रन्थालयः। अग्रे सुव्यवस्थितसङ्गणकप्रयोगशालां पश्यामः। सुव्यवस्थितसङ्गणकप्रयोगशालां पश्यतु। अत्र सङ्गणकविज्ञानम् अत्युत्तमरीत्या पाठयन्ति। छात्रावासस्य विषये पश्यामश्चेत् शुद्धप्रकोष्ठाः, केरळीयभोजनं, तन्तुजाल अथवा अन्तर्जालव्यवस्था च अत्र कल्पितमस्ति। तेन सह छात्राणां शारीरिक अभिवृद्ध्यर्थं व्यायामशाला च अत्र द्रष्टुं शक्नुमः। सर्वेषां छात्राणां सुरक्षा तु सदा तैः क्रियते। न केवलं छात्रावासः, एतत् अस्माकं गृहमेव वर्तते। अन्यसंस्थानाम् अपेक्षया अस्माकं विश्वविद्यालये छात्राः सर्वे अत्यल्पेन शुल्केन पठितुं शक्नुवन्ति। एवं च सर्वेषां कृते 100% छात्रवृत्तिरपि अत्र कल्पितमस्ति। क्रीडाङ्गणस्य मान्त्रिकतां पश्याम। बुद्धि, शक्ति, धैर्य, क्षमताप्रदर्शनेन अनेक विजयसमन्विताः भवन्ति। साम्प्रतं भवताम् अवसरः अस्माकं साहसिकयात्रां सम्मिलितुम्। अत्रत्य छात्राः राष्ट्रीयस्तरे अपि तेषां प्रतिभां प्रदर्शितवन्तः सन्ति। प्राक्शास्त्री, शास्त्री, आचार्य, विद्यावारिधि, शिक्षाशास्त्री, एकीकृतशिक्षकशिक्षाकार्यक्रमः सर्वं प्रचाल्यमानः। तेषु साहित्य, वेदान्त, व्याकरण, ज्योतिषम् इत्यादि भिन्नभिन्नशास्त्राणाम् अध्ययनम् अध्यापनं च वर्तते। न केवलं पाठ्यांशानां पाठनं, तेन सह सीटेट्, नेट् इत्यादि विविधस्पर्धापरीक्षासु जयं प्राप्तुमपि छात्राः अत्र प्रशिक्षणं प्राप्नुवन्ति। पाठ्यक्रमादतिरिच्य विशिष्टरूपेण योगा, नृत्यं च अत्र पाठयन्तः सन्ति। मनोविज्ञानप्रयोगशाला, मनसः विश्लेषणम्, अन्तःशक्तीनां दृढीकरणं च अत्र सम्भवति। छात्राणाम् इच्छानुसारम् अल्पाहारान् स्वीकर्तुं पृथक् व्यवस्था अत्र कल्पिता। विविधकार्यक्रमाणां सञ्चालनार्थम् उत्तमसभागारस्य व्यवस्था अत्र कृता। विशिष्टदिनानां सुष्ठु आचरणं च अत्र जायमानमस्ति। एवमेवम् अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य गुरुवायूर् परिसरस्य वैशिष्ट्यं वयं दृष्टवन्तः। अग्रिमचलच्चित्रे पुनः मिलामः। तावत्पर्यन्तं राम राम।